स्तुतिशतकम् पाण्डित्यं परमेश्वरि स्तुतिविधौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि गुम्फनानि विगलद्गर्वाणि शर्वाणि ते स्तोतुं त्वां परिफुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः तापिञ्जस्तपगद्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमोमुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्रानपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्दूरन्ति च ये पुरन्दरवधूसीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममि पायासुः परमेश्वरप्रणयिनी पादोद्भवाः पांसवः कामाडम्बरपूरया शशिरुचाकं रश्मितानां त्विषा कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षीणपराक्रमप्रकटनं सम्भावयन्तीदृशा श्यामाक्षीरसहोदरस्मितरुचिप्रक्षालिता शान्तरा कामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनामानने सीमाशून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्यां कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलहरीदशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसि च प्रागल्भ्यनाडिन्धमैः कम्पातीरचरैर्धनस्तनपरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजःसञ्चयपाटवेन किरणानुष्णद्युतेर्मुष्णति काञ्चीमध्यगतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोः नेत्रत्विषापत्रितं
कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्ची मध्यमहामनिर्विजयते काचित् कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनीनीकाश वाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपते राकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमा बिभ्रति कम्पायास्तटसीं निकापितटिनी कारुण्यपाथोमयी ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भावयोः रेखा यत्कचसीं निशेखरदशां नैशाकरी गाहते औन्नत्यं परमेति येन समहान् मेनासखः सानुमान् कम्पातीरविहारिणा सशरणास्तेनैव धाम्ना वयम् अक्ष्णोश्च स्थनयोः श्रियाश्रवणयोः बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्येपयन् काञ्चीसीम्नि च कास्तिकोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं कालायश्छवितस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्योष्णनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके तन्वानं निजकेलिसौधसरणिं नैसर्गिकीनां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अम्भोवञ्चन चुञ्चु किञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छविपाकशासनमनेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालङ्क्रियमानपङ्कजवनी वैरागमप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्याञ्चिता काञ्चीसीमनि कामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्बभवत्कटाक्षरजनी मन्देऽपि मन्दस्मित ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनम् द्राक्षामाक्षिकमाधुरीमदभर व्रीडाकरी वैखरी कामाक्षि स्वयमातनोत्यभिस्मृतिं वामे क्षणेव क्षणात् कालिन्दी जलकान्तयस्मितरुचिस्वर्वाहिनी पाथसी प्रौढध्वान्तरुच स्फुटाधरमः लौहित्यसन्ध्योदये माणिक्योपलकुण्डलांशुशिखिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षिराजन्ति ते कलकलर्णत्काञ्ची काञ्ची विभूषणमालिका
कचभरलसच्चन्द्राचन्द्रावतंसधर्मिणी कविकुलगिरश्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पाकम्पातटे जगदम्बिका सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनो भवजित्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम् भ्रमरितसरित्कूले नीलोत्पलप्रभयाभया नतजनतमः खण्डीतुण्डीरसीं निविजृम्भते अचलतपसा मेकः पाकः प्रसूनशरासन प्रतिभटमनोहारी नारीकुलैकशिखामणिः मधुरवचनाः मन्दस्मेराः मतङ्गजगामिनः तरुणिमजुषस्तापिञ्छाभाः तमः परिपन्थिनः कुचभरनताः कुर्युर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्चीभाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडाचूडालकुन्तलबन्धुराः रुचिररुचिभिस्तापिञ्छश्री प्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्चीलीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखाराते रक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डास्तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानामरुन्तुदशेखराः नयनसरणेर्नेदीयांसः कदानुभवन्ति मे तरुणजलदश्यामा शम्भोः तपः फलविभ्रमाः अचरममिषुं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने चङ्क्रम्येऽहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदरं भरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमतिमयि ते किञ्चित् काञ्चीपुरीमणिदीपिके मुनिजनमनः पेटीरत्नं स्फुरत्करुणानटी विहरणकलागेऽहं काञ्चीपुरीमणिभूषणं जगति महतो मोहव्याधेः नृणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भताम् मुनिजनमनोधाम्ने धाम्ने वचोमयजाह्नवी हिमगिरितटः प्राग्भारायाक्षराय परमात्मने विहरणजुषे काञ्ची देशे महेश्वरलोचन त्रितयसरक्रीडा सौधाङ्गनाय नमो नमः मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिधेः सुचरितफलं काञ्चीभाजो
जनस्य पचेलिमं हिमशिखरिणो वंशस्यैकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानदी सखितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढप्रोद्यते कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटी निकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चा युधि परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु धिषणा पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्री पात्रीवतं सितकुन्तलां शमितदुरितस्तम्भां कम्पानदीनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतं सधर्मिणीं परिमलपरीपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैधीभावं शशिन्यरुणातपम् अपि च जनयन् कम्बोः लक्ष्मीमनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे च कास्ति पराक्रमः पुरदमयितुर्वामोत्सङ्गस्थलेन रसज्ञया सरसकविता भाजां काञ्चीपुरोदरसीमया तटपरिसरैर्निहाराद्रेः वचोभिरकृत्रिमैः किमिव न तुलामस्मच्चेतो महेश्वरि गाहते नयनयुगलीमस्माकीनां कदानुफले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशानाः घनस्तननमृताः सुकृतविभवाः प्राञ्चः काञ्चीवतंस धुरन्धराः मनसि जयशः पारम्पर्यं मरन्दझरीसुवां कविकुलगिरां कन्दं कम्बानदीतटमण्डनं मधुरललितं मत्कं चक्षुः मणीषिमनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमोजालां नीलारविन्दविलोचनां दहनविलसत्फालां लीलागताश्रितकाञ्चिकां करधृतलसच्छूलां कालारिचित्ताहरां परां मनसि जधनुशालामेलालकां समुपास्महे कलालीलाशाला कविकुलवचः कैरववनी शरज्योत्स्नाधारा शशधरशिं शुश्लाघ्यमुकुटी पुनीतेनः कम्पा पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी नमस्तान्नम्रेभ्यस्तनकलश भारेण गुरुणा दधानेभ्यश्चूडाभरणममृतस्यन्दिशिशिरं सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरितः यशो व्यापारेभ्यः सुकृतविभवेभ्यो रतिपतेः असूयन्ती काचिन्मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ती चरणनखचन्द्रांशुपटलैः तमोमुद्रां विद्रा वयतु मम काञ्चीनिलयन हरोत्सङ्गः श्रीमन्मणिगृहमः दीपकलिका
अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ति स्वयमहो गलत्कम्पाशम्पा परिलसति कम्पापरिसरे सुधाडिण्डीरश्रीस्मितरुचिषु तुण्डीरविषयम् परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रा स्तबकयतु मे काङ्क्षिततरुं दृशामैशानीनां सुकृतफल पाण्डित्यगरिमा कृपाधाराद्रोणी कृपणधिषणानां प्रणमतां निहन्त्री सन्तापं निगममकुटोत्तं सकलिका पराकाञ्चीलीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषां विषमशरवीरध्वजपटी सखी कम्पानद्याः पदहसितपाथोजयुगली पुराणी पायान्नः पुरमथन साम्राज्यपदवी दरिद्राणामध्ये दरदलित तापिञ्च सुषमाः स्तनाभोगक्लान्तास्तरुणहरिणाकाङ्कितकचाः हराधीनानाना विबुधमुकुटीचुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्थेमा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढावदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणात्ते कामाक्षि भ्रमरसुषमा शिक्षणगुरुः कटाक्षं व्याक्षेपो मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सरिद्वीची नीचीकरणपटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरस्ताद्भवरुजाम् प्रचारस्ते कम्पातटविहृतिसम्पादिनी शिवे इमां याज्ञामूरी कुरु जननि दूरी कुरु तमः परिपाकं मत्कं सपदि बुधलोकं च नय माम्।